वायुपुराणम् उत्तरार्धम् चतुश्चत्वारिंशोऽध्यायः गया महात्म्यम् नारद उवाच गयासुरः कथं जातः किं प्रभाव किमात्मकः तपस्तप्तं कथं तेन कथं देहपवित्रता सनत्कुमार उवाच विष्णोर्नाभ्यं भुजाज्जातो ब्रह्मालोकपितामहः प्रजा ससर्ज संप्रोक्तः पूर्वं देवेन विष्णुना आसुरेणैव भावेन ह्यसुरान् सृजत्पुरा सौमनस्येन भावेन देवान् सुमनसो सृजत् गयासुरो सुराणाञ्च महाबलपराक्रमः योजनानां सपादञ्च शतं तस्योच्छ्रयस्मृतः स्थूलषष्टेर्योजनानां सृष्टोऽसौ वैष्णवस्मृतः कोलाहलगिरिवरे तपस्तेऽप्ये सुदारुणम् बहुवर्षसहस्राणि निरुच्छ्वासं स्थिरोऽभवत् तत्तपस्तापिता देवाः संक्षोभं परमं गताः ब्रह्मलोकं गता देवाः प्रोच्युस्ते तत्पितामहम् गयासुरा द्रक्षदेव ब्रह्मा देवं ततो ब्रवीत् व्रजाम शंकरं देवा ब्रह्माद्याश्च गता शिवं कैलासे चाब्रुवन्नत्वा रक्षदेव महासुरात् ब्रह्माद्यान ब्रवीच्चम्भोर् व्रजाम शरणं हरिं क्षीराब्धौ देवदेवेशः स न श्रेयो विधास्यति ब्रह्मा महेश्वरो देवा विष्णुं नत्वा प्रतुष्टुः देव ऊचुः ॐ नमो विष्णवे भर्त्रे सर्वेषां प्रभ विष्णवे रोचिष्णवे जिष्णवे च राक्षसादिग्रसिष्णवे धरिष्णवे किलस्यास्य योगिनां पारयिष्णवे वर्धिष्णवे ह्यनन्ताय नमो भ्राजिष्णवे नमः सनत्कुमार उवाच एवं स्तुतो वासुदेवः सुराणां दर्शनं ददो किमर्थमागता देवा विष्णुनोक्तास्तमब्रुवन् गयासुरभयाद्देव रक्षास्मानब्रविद्धरिम् ब्रह्माद्यायान्तु तं दैत्यम् आगमिष्याम्यहं ततः केशवो गरुडारूढढोवरं धातुं गयासुरे सर्वे स्वं स्वं समास्ताय ययुर्वाहनमुत्तमम् ऊचुस्तं वासुदेवाद्याः किमर्थं तप्यते त्वया सन्तुष्टा स्वागता सर्वे वरं ब्रूहि गयासुर गयासुर उवाच यदि तुष्टास्तमे देवा ब्रह्मविष्णो महेश्वराः सर्वदेवद्विजातेभ्यो यज्ञतीर्थशिलोच्चयात् देवेभ्यो ते परित्रोऽहं ऋषिभ्योऽपि शिवाव्ययात् मन्त्रेभ्यो देवदेवेभ्यो योगिभ्यश्चापि सर्वशः
न्यासेभ्यश्चापि कर्मेभ्यो धर्मेभ्यश्च तथा पुनः ज्ञातेभ्यो ते पवित्रेभ्यः पवित्रस्यां सदा सुराः पवित्रमस्तु तं देवा दैत्यमुक्त्वा ययुर्दिवम् दैत्यं दृष्ट्वा च स्पृष्ट्वा च सर्वे हरिपुरं ययुः शून्यं लोकत्रयं जातं शून्यायमपुरीह्यभूत् यम इन्द्रादिभिः सार्धं ब्रह्मलोकं ततो गमत् ब्रह्माणमुचिरे देवा गयासुरविलोपिताः त्वया दत्तोऽधिकारो वै गृहाणत्वं पितामह ब्रह्मा ब्रवीत् ततो देवान् व्रजामो विष्णुमव्ययम् ब्रह्मादयो ब्रुवन् विष्णुं त्वया दत्तवरे सुरे तद्दर्शनात् ययुः स्वर्गं शून्यं लोकत्रयं ह्यभूत् देवैरुक्तो वासुदेवो ब्रह्माणं स वचो ब्रवीत् गत्वा सुरं प्रार्थयस्व यज्ञार्थं देहि देहकम् विष्णुक्त सत्सुरो ब्रह्मा गत्वा पश्यन् महासुरम् गयासुरो ब्रविद्दृष्ट्वा ब्रह्माणं त्रिदशै सह सम्पूज्योत्थाय विधिवत् प्रणतश्रद्धयान्वितः गयासुर उवाच अद्य मे सफलं जन्म अद्य मे सफलं तपः यदा गतो तिथिर्ब्रह्मा सर्वं प्राप्तं मयाद्य वै योगिन् योगाङ्गवित् सर्वलोकस्वामिन् पितर्गुरो यदर्थमागतो ब्रह्मं तत् कार्यं करवाण्यहम् ब्रह्मोवाच पृथिव्यां यानि तीर्थाणि दृष्टानि भ्रमता मया यज्ञार्थं न तु ते तानि पवित्राणि शरीरतः त्वया देहे पवित्रत्वं प्राप्तं विष्णो प्रसादतः अत पवित्रं देहं त्वं यज्ञार्थं देहि मे सुर गयासुर उवाच धन्योऽहं देवदेवेश यद्देहं प्राप्यते त्वया पितृवंश कृतार्थो मे देहे यागं करोषि चेत् त्वयैवोत्पादितो देहः पवित्रस्तु त्वया कृतः सर्वेषामुपकाराय योगो वश्यं भवत्विति इत्युक्त्वा सोपतद्भूमौ श्वेतकल्पे गयासुरः नैरृतिं दिशमाश्रित्य तदा कोलाहले गिरौ शिरकृत्वोत्तरे दैत्यः पादौ कृत्वा तु दक्षिणे ब्रह्मा संभृत संभारो मानसान् ऋत्विजो सृजत् अग्निशर्माणमृतं शौनकं याञ्जलिं मृदुम् कुमुतिं वेद कौण्डिल्यं हरितं काश्यपं कृपम् गर्गं कौशिक वासिष्ठो मुनिं भारग्वमव्ययम् वृद्धं पाराशरं कण्वं पाण्डव्यं श्रुते केवलम् श्वेतं सुतालं दमनं सुहोत्रं कङ्कमेव च लौकाक्षिञ्च महाबाहुं जैगेशव्यं तथैव च
दधि पंच मुखं विप्रम वृषभं कर्कमेव च कात्यायनं गोभिलं च मुनिमुग्र महाव्रतम् सुपालकं गौतमं च तथा वेद शिरोव्रतम् जटामालिनमव्यग्रं चाटुहासं च दारुणम् आत्रेयं चाप्यं गिरस मोपमन्युं महाव्रतम् गोकर्णं च गुहावासं शिखण्डे नमो माव्रतम् एतानन्यांश्च विप्रेन्द्रान् वेधालोकपितामहः परिकल्प्या करोद्यागं गयासुरशरीरके अग्निशर्मापे पञ्चाग्नेन् मुखादेतानथासृजत् दक्षिणाग्निं गार्हपत्या हवनीयो तपोव्ययः सत्यावसत्यो देवर्षे येषु यज्ञा प्रतिष्ठिताः यज्ञस्य च प्रतिष्ठार्थं विप्रेभ्यो दक्षिणां ददौ हुत्वा पूर्णाहुतिं ब्रह्मा स्नात्वा च बभ्रुतेन तु यज्ञयोपं सुरैः सार्धं समानीय व्यरोपयत् ब्रह्मण सरसां सृष्टे सरस्येवाश्रितं शुभम् चलितश्च केतो ब्रह्मा धर्मराजमभाषत जाता गृहे तव शिला समानीया विचारयन् दैत्यस्य शीघ्रं शिरसे तां धारय ममाज्ञया निश्चलार्थं यमश्रुत्वा धारयन्मस्तके शिलाम् शिलायां धारिता यान्तो तशिलश्चासुरोचलत् देवानोचेत रुद्रादीन् शिलायां निश्चला किल तिष्ठन्तु देवा सकलास्तत्युक्त्वा च ते स्थिताः देवा पादैर्लक्षयित्वा तथापि चलितो सुरः ब्रह्मात व्याकुलो विष्णुं गतक्षीराब्धिशायिनं तुष्टाव प्रणातो भूत्वा नत्वा चाद्रुत्य तं प्रभुं ब्रह्मवाच ब्रह्माण्डस्य पतेनाथ नमामि जगतां पतिम् गतिं कीर्तिमतां द्रोणां मुक्ते भुक्तिप्रदायकम् गतिं कीर्तिमतां द्रोणां भुक्तिमुक्तिप्रदायकम् विश्वक्सेनो ब्रवीत् विष्णुं देवत्वां स्तौति पद्मजः हरिराहानयत्वं तं विष्णोक्तसत्तमानयत् अजमोचे हरिकस्मात् आगतोऽसि वदस्वत ब्रह्मोवाच देवदेव कृते यागे प्रचच्चाल गयासुरः शिलायां देवरूपिण्यां न्यस्तायां तस्य मस्तके रुद्रादिषु च देवेषु संस्थितेष्वसु रोचलत् इदानीं निश्चलार्थं हि प्रसादं कुरु माधव ब्रह्मणो वचनं श्रुत्वा ह्याकृष्य स्वशरीरतः मूर्तिं ददो निश्चलार्थं ब्रह्मणे भगवान् हरिः आनीय मूर्तिं ब्रह्मापि शिलायं समधारयत्
तथापि चले संवीक्ष्य पुनर्देव मथाह्वयत्। आगत्य विष्णु क्षीराब्धे शिलायां संस्थितो भवत्। जनार्दनाभिधानेन पुंडरीकेति नामतः शिलायां निश्चलार्थं हि स्वयमादिगदाधरः। निश्चलार्थं पञ्चधासे शिलायां प्रपितामहः पितामहोत फल्ग्वीषः केदारकनकेश्वरः। ब्रह्मास्थित स्वयं तत्र गजरूपी विनायकः। गयादित्यश्चोत्तरार्को दक्षिणार्कस्त्रिधारविः। लक्ष्मी सीताभिधानेन गौरी च मंगलाह्वया गायत्री चैव सावित्री त्रिसंध्या च सरस्वती। इंद्रो बृहस्पति पूषा वसवोष्टौ महाबलाः। विश्वे देवाश्चाश्विनेयौ मारुतो विश्वनायकः। सयक्षोरग गंधर्वास्तस्तुर्देवास्वशक्तिभिः। आद्यया गदया चासो यस्माद्दैत्य स्थिरीकृतः। आद्यया गदया चासो यस्माद्दैत्य स्थिरीकृतः। स्थित इत्येव हरिणा तस्मादादि गदाधरः। पूचे गया सुरो देवान् किमर्थं वञ्चेतो ह्यहम्। यज्ञार्थं ब्रह्मणे दत्तं शरीर मम लम्मया। विष्णोर्वचन मात्रेण किं न स्यां निश्चलो ह्यहम्। यत्सुरै पीडितोत्यर्थं गदया हरिणा तथा पीडितो यद्यहं देवाः प्रसन्ना सन्तु सर्वदा। गदाधरादयस्तुष्टाः प्रोच्युः सार्धं गयासुरम्। वरं ब्रूहि प्रसन्नास्मो देवानो चे गयासुरः। यावत् पृथ्वी पर्वताश्च यावच्चन्द्रार्कतारकाः तावच्चिलायां तिष्ठन्तो ब्रह्म विष्णु महेश्वराः। अन्ये च सकला देवा मन्नाम्ना क्षेत्रमस्तु वे। पञ्चक्रोशं गयाक्षेत्रं क्रोशमेकं गयाशिरः। तन्मध्ये सर्वतीर्थानि प्रयच्छन्तो हितं नृणाम्। स्नानादितर्पणं कृत्वा पिण्डदानात् फलाधिकम्। महात्मा वै सहस्रञ्च कुलानां चोद्धरिन्नरः। व्यक्तव्यक्तस्वरूपेण यूयं तिष्ठत सर्वदा। गदाधर स्वयं लोकात् भूयात् सर्वगणशनात्। श्राद्धं सपिण्डकम् येषां ब्रह्मलोकं प्रयान्तु ते। ब्रह्महत्यादिकं पापं विनश्यतु च सेविनां। नैमिषं पुष्करं गङ्गा प्रयागश्चाभिमुक्तिकम्। एतान्यन्यानि तीर्थानि दिवि भुव्यन्तरिक्षतः। समायान्तु सदा नॄणां यच्छन्तु हितं सुराः। किं बहूक्त्या सुरगणा युष्मा स्वे कापि देवता। चिन्न तिष्ठेदहं चापि समयप्रतिपल्यताम्। गयासुरवच श्रुत्वा प्रोच्युर्विष्बाधयः सुराः।
त्वया यत्प्रार्थितं सर्वं तथा भविष्यत्य संशयम् अस्मत्पादानर्चयित्वा यास्यन्ते परमां गतिम् देवैर्दत्तवरो दैतेयो हर्षितो निश्चलो भवत् स्थितेषु चैव देवेषु ब्राह्मणेभ्यो ददावजः ग्रामांश पञ्चपञ्चाशत् पञ्चक्रोशीं गयं तथा गृहान् कृत्वा ददौ दिव्यान् सर्वोपस्कर संयुतान् कामधेनुं कल्पवृक्षं पारिजातादि कंस्तरून् महानदीं क्षीरवहां घृतकुल्यास्ततैव च मधुश्रवां मधुकुल्यां दद्याद्याढ्य सरांसि च सुवर्णदीर्घिकां चैव बहूनन्नादिपर्वतान् भक्ष्यभोज्य फलादींश्च सर्वं ब्रह्मा सृजन् ददौ नया च यध्वं विप्रेन्द्र अन्यानुक्त्वा ददावजः दत्त्वा ययो ब्रह्मलोकं नत्वा ह्याधिगदाधरम् धर्मारण्ये तत्र धर्मं याजयित्वा ययाचिरे धर्मयागे च लोभाद्वये प्रतिगृह्य धनादिकम् ततो ब्रह्मा समागत्य भ्रमणां च शापः कृतवन्तो यतो लोभं मद्दत्तेष्वकीलेष्वपि तस्माद्रोणाधिकायोऽयं भविष्यन्ते सदा द्विजाः युष्माकं स्याद्वारिवहा नदीपाषाणपर्वताः नद्यादयो वारिवहा मृण्मयाश्च तथा गृहाः कामधेनो कल्पवृक्षो मल्लोकमुपतिष्ठताम् एवं शप्ता ब्रह्मणा ते प्रार्थयन्तो ब्रुवन्नजम् त्वया यद्दत्तमखिलं तत्सर्वं शापतो गतम् जीवनार्थं प्रसादं न भगवान् कर्तुमर्हसि तच्छ्रुत्वा ब्रह्मणान् ब्रह्मा प्रोवाचेदं दयान्वितः तीर्थोपजीविकायोऽयम् आचन्द्राक्कं भविष्यत लोका पुण्यागयायं ये श्रद्धिनो ब्रह्म लोकगाः लोका पुण्यागयायां ये श्रद्धिनो ब्रह्म लोकगाः युष्माण्ये पूजयिष्यन्ते तैरहं पूजितः सदा आक्रान्तं दैत्यजठरं धर्मेण विरजाद्रिणां नाभिकोप समीपे तु देवीया विरजास्थिता तत्र पिण्डादिकं कृत्वा त्रिसप्तकुलमुद्धरे महेन्द्रगिरेणातस्य महेन्द्रगिरिनाथस्य कृतौ पादौ सुनिश्चलो तत्र पिण्डादिकृत्सप्त कुलान् युद्धरते नरः इति श्रीमहापुराणे वायुप्रोक्ते गयामाहात्म्यं नाम चतुश्चत्वारिंशोऽध्यायः।